श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धहर्षापिपूरितायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 18 शशिकलै स्वयंवरम्। ओं नमः चण्डिकायै। व्यास उवाच श्रुत्वा तद्वचनं श्यामा प्रेमयुक्ता बभूवः। प्रतस्ते ब्राह्मणस्तस्मात् स्थानादुक्त्वा समाहितः। सा तु पूर्वानुरागात् वै मग्ना प्रेम्णातिसञ्चला। कामबाणहते वास गते तस्मिन् द्विजोत्तमे। अथ कामार्तिदा प्राह सखीं सन्दोनुवर्तिनीं। विकारश्च समुत्पन्नो देहे यच्छ्रवणादनु। अज्ञातरसविज्ञानं कुमारं कुलसम्भवं दुनोति मदनपापः। किं करोमि क्वयामि च। स्वप्नेषु वा मया दृष्टः पञ्चबाण इव परः। तपते मे मनोद्यर्थं विरहाकुलितं मृदु। चन्दनं देहलग्नं मे विषवत् भाति भामिने। स्थिरघियं सर्पवच्चैव चन्द्रपादाक्षवन्निवत्। न च हर्म्येवनेशं मे दीर्घिकायां न पर्वते न दिवा न निशायां वा। न शुकं सुखसाधनैः न शय्या न च ताम्बूलं न गीतं न च वादनं। प्रीणयन्ति मनोमेद्य न तृप्ते मम लोचने। प्रायां यद्यवने तत्र यत्रासौ वन्तते शटः। भीतास्मि कुलसञ्जायाः परतन्त्रपितुस्तथा। स्वयंवरं पिता मेद्य न करोति करोमि किं। दास्यामि राजपुत्राय कामं सुदर्शनाय वै। सन्त्यन्ये पृथिवीपालाः शतश संवृद्धर्धयः। न रमणीया न मे तेद्य राज्यहीनोऽप्यसौ मतः। व्यासौ वाच एकाकी निर्धनश्चैव बलहीन सुदर्शनः। वनवासी फलाहारः तस्याचित्ते सुसंस्थितः। वाग्बीजस्य सभासिद्धिः तस्या येषाप्युपस्थिता। सोऽपि ध्यानपरोऽत्यन्तं जजाप मन्त्रमुत्तमं। स्वप्ने पश्यत् यसौ देवीं विष्णुमायामखण्डितं। विश्वमातरमव्यक्तां सर्वसम्पत्कराम्बिकां। शृङ्गवेरपुराध्यक्षो निषादसमुपेत्य तं। ददौ रथवरं तस्मै सर्वोपस्करसंयुतं। चतुर्भिस्तुरगैर्युक्तं पताकावरमण्डितं। जैत्रं राजसुतं ज्ञात्वा ददौ चोपायनं तदा। सोऽपि जग्राहतं प्रीत्या मित्रत्वेन सुसंस्थितं। वन्यैर्मूलफलैः सम्यक् अर्चयामास सम्परं। कृतातिथ्ये कथे तस्मिन् निषादाति पदौ तदा। मुनयः प्रीतियुक्तास्ते तमोचुस्तापसामितः। राजपुत्रध्रुवं राज्यं प्राप्स्यसि त्वं च सर्वथा। स्वल्पैरहोभिरव्यग्रह प्रतापान्नात्र संशयः। प्रसन्ना तेऽम्बिका देवी वरदा विश्वमोहिनी। सहायस्तु सुसम्पन्नो न चिन्तां कुरु सुव्रत। मनोरमां ततोचुस्ते मुनयः संशितव्रताः। पुत्रैस्तेद्यधराधीशो भविष्यति शुचिस्मिते। सा तानुवाच तन्वङ्गी वचनं वोस्तु तत्फलं। दासोऽयं भवतां विप्राः किं चित्रं सदुपासनात्। न सैन्यं सचिवाकोशो न सहायश्च कश्चन। केन योगेन पुत्रो मे राज्यं प्राप्तुमिहार्हति। आशीर्वादैश्च वो नूनं पुत्रोऽयं मे महीपतिः भविष्यति न सन्देहो भवन्तो मन्त्रवित्तमाः। व्यासो वाचा रथारूढसमेधावी यत्र याति सुदर्शनः। अक्षौहिणी समावृत्त इवा भाति स तेजसा। प्रतापो मन्त्रबीजस्य नान्य कश्चन भूपते। एवं वै जपतस्तस्य प्रीतियुक्तस्य सर्वथा। सम्प्राप्य सद्गुरोर्बीजं कामराजाख्यमद्भुतं। चपेत्यस्तु शुचिशान्तः सर्वान् कामानवाप्नुयात्। न तदस्ति पृथिव्यां वा दिवि वापि सुदुर्लभं। प्रसन्नाया शिवायाश्च यदप्राप्यं नृपोत्तम।
ते मन्दास्तेति दुर्भाग्या रोगैस्ते समभिद्रुताः येषां चित्तेन विश्वासो भवेतं पार्श्वनाथिषु या माता सर्वदेवानां युगादौ परिकीर्तिता आदिमातेति विख्याता नाम्नां तेन गुरुत्वः बुद्धिकीर्तिर्धृतिर्लक्ष्मीः शक्तिश्रद्धामतिस्मृतिः सर्वेषां प्राणिनां सा वै प्रत्यक्षं वै विपासते न जानन्ति नरा ये वै मोहिता मायया किल न भजन्ति कुतर्गज्ञां देवीं विश्वेश्वरीं शिवां ब्रह्मा विष्णु तथा शम्भुः वासवो वरुणो यमः वायुरग्निकुबेरश्च त्वष्टा पूषास्विनौ भगः आदित्या वसवो रुद्रा विश्वे देवा मरुद्गणाः सर्वे ध्यायन्ति तां देवीं सृष्टिस्थित्यन्तकारिणीम् को न सेवेत विद्वान् वै तां शक्तिं परमात्मिकां सुदर्शनेन सा ज्ञाता देवी सर्वार्यदा शिवा ब्रह्मैव साति दुष्प्राप्यो विद्या विद्यास्वरूपिणी योगगम्या पराशक्तिः मुमुक्षूणां च वल्लभा परमात्मस्वरूपं को वेतुमर्हति तां विना या सृष्टिं त्रिविधां कृत्वा दर्शयत्यखिलात्मने सुदर्शनस्तु तां देवीं मनसा परिचिन्तयन् राज्यलाभात् परं प्राप्य सुखं वै कानने स्थितः सापि चन्द्रकलाद्यर्थं कामबाणप्रपीडिता नानोपसारैरनिशं ददार दुःखितं वपुः तावत् तस्याः पिता ज्ञात्वा कन्यां पुत्रवरार्दिनीं सुबाहुपारयामास स्वयंवरमदन्त्रितः स्वयंवरस्तु त्रिविधो विद्वद्भिः परिकीर्तितः राज्ञां विवाहयोग्यो वै नान्येषां कथितः किल इच्छा स्वयंवरश्चैको द्वितीयश्च पणाभितः यथा रामेण भग्नं वै त्र्यम्बकस्य शरासनं तृतीयशैर्यशुल्कस्य शूराणां परिकीर्तितः इच्छा स्वयंवरं तत्र चकार नृपसत्तमः शिल्पिभिः कारिका मञ्जाः सुबैरास्तरणैर्युताः तदच्च विविधाकाराः शुक्लुप्ता सप्यमण्डपाः एवं कृतेति संवारे विवाहार्थं सुवितरे सखीं शशिकला प्राह दुःखिता चारुलोचना इतं मे मातरं ब्रूहि त्वमेकान्ते वचो मम मया वृतपतिश्चित्ते ध्रुवशन्ति सुतशुभः न अन्यं वरं वरिष्यामि तमृते वै सुदर्शनं समे भर्ता नृपसुतो भगवत्या प्रतिष्ठितः व्यासोवाच इत्युक्ता सा सखी गत्वा मातरं प्राह सत्वरा वैदर्भीं विजने वाक्यं मधुरं मञ्जुभाषिणी पुत्री ते दुःखिता प्राह साध्वीतां मन्मुखेन यत् शृणुत्वं कुरु कल्याणी तत्तिदं त्वरिताधुना भारद्वाजाश्रमे पुण्ये ध्रुवसन्ति सुतोऽस्ति यः समे भर्ता वृतश्चित्ते नान्य भूपं वृणोम्यहं व्यासोवाच राज्ञी तद्वचनं श्रुत्वा स्वपदौ गृहमागते निवेदयामास तदा पुत्री वाक्यं यथा ततम् तच्छ्रुत्वा वचनं राजा विस्मितः प्रहसन्मुहुः भार्यामुवाच वैदर्भीं सुबाहुस्तुरुतं वचः सुब्रूजानासि बालोऽसौ राज्यान्निष्कासितो वने एकाकी सह मात्रा वै वसते निर्जने वने तत्कृते निहतो राजा वीरसेनो युधाजिता स कथं निर्धनो भर्ता योग्यस्याच्चारुलोचने ब्रूहि पुत्रीं ततो वाक्यं कदाचिदपि विप्रियम् आगमिष्यन्ति राजानः स्थितिमन्तस्वयंवरे इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे शशिकलया मातरं प्रति सन्देहप्रेषणं नाम अष्टादशोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।